ओ, सुराचार्याय विद्महे देवपूज्याय धीमहि तन्नो गुरु प्रचोदयात् तेजोमयं शक्तित्रिशूलहस्तं सुरेन्द्रसङ्गस्तुतपादपङ्कजम् तेजो निधं मत्स्यगदं द्विबाहुं गुरुं भजे मानस पङ्कजेहम् गुरवे नमः ॐ गुणवराय नमः ॐ गोत्रे नमः ॐ गोचराय नमः ॐ गोपतिप्रियाय नमः ॐ गुणिने नमः ॐ गुणवतां श्रेष्ठाय नमः ॐ गुरूणां गुरवे नमः ॐ अव्ययाय नमः ॐ जैत्रे नमः ॐ जयन्ताय नमः ॐ जयदाय नमः ॐ जीवाय नमः ॐ मनन्दाय नमः ॐ जयावहाय नमः ॐ अङ्गिरसाय नमः ॐ मध्वरासक्ताय नमः ॐ विविक्ताय नमः ॐ मध्वरत्कृत्पराय नमः ॐ वाजस्पदये नमः ॐ वशिने नमः ॐ वश्याय नमः ॐ वरिष्ठाय नमः ॐ वाग्विचक्षणाय नमः ॐ चित्तशुद्धिकराय नमः ॐ श्रीमते नमः ॐ चैत्राय नमः ॐ चित्रशिखण्डिजाय नमः ॐ बृहरथाय नमः ॐ बृहभानवे नमः ॐ बृहस्पतये नमः ॐ मभीष्टदाय नमः ॐ सुराचार्याय नमः ॐ ाराध्याय नमः ॐ सुरकार्यकृतोद्यमाय नमः ॐ गीर्वाणपोषकाय नमः ॐ धन्याय नमः ॐ गीष्पदये नमः ॐ गिरीशाय नमः ॐ अनखाय नमः ॐ धीवराय नमः ॐ धिषणाय नमः दिव्यभूषणाय नमः ॐ देवपूजिताय नमः ॐ धनुर्धराय नमः ॐ दैत्यहन्त्रे नमः ॐ दयासाराय नमः ॐ दयाकराय नमः ॐ दारिद्र्यनाशनाय नमः ॐ धन्याय नमः ॐ दक्षिणायनसम्भवाय नमः ॐ धनुर्मीनाधिपाय नमः ॐ देवाय नमः ॐ धनुर्बाणधराय नमः ॐ हरये नमः ॐ अङ्गिरो वर्षसञ्जाताय नमः ॐ अङ्गिरसगुलोद्भवाय नमः ॐ सिन्धुदेशाधिपाय नमः ॐ धीमते नमः ॐ स्वर्णकायाय नमः ॐ चतुर्भुजाय नमः ॐ हेमाङ्गदाय नमः ॐ हेमवपुषे नमः ॐ हेमभूषणभूषिताय नमः ॐ पुष्यनाथाय नमः ॐ पुष्यरागमणिमण्डनमण्डिताय नमः ॐ काशपुष्पसमानाभाय नमः ॐ इन्द्रादिदेवदेवेशाय नमः ॐ असमानबलाय नमः ॐ सत्त्वगुणसम्पद्विभावसवे नमः ॐ भूसुराभीष्टदाय नमः ॐ भूरियशस्सी नमः ॐ पुण्यविवर्धनाय नमः ॐ धर्मरूपाय नमः ॐ धनाध्यक्षाय नमः ॐ धनदाय नमः ॐ धर्मपालनाय नमः ॐ सर्ववेदार्थतत्त्वज्ञाय नमः ॐ सर्वावद्विनिवारकाय नमः ॐ सर्वपापप्रशमनाय नमः ॐ स्वमदानुगदामराय नमः ॐ ऋग्वेदपारगाय नमः ॐ वृक्षराशिमार्गप्रचारकाय नमः ॐ सदानन्दाय नमः सत्यसन्धाय नमः ॐ सत्यसङ्कल्पमानसाय नमः ॐ सर्वागमज्ञानाय नमः ॐ सर्वज्ञाय नमः ॐ सर्ववेदान्तविदुषे नमः ॐ ब्रह्मपुत्राय नमः ॐ ब्राह्मणेशाय नमः ॐ ब्रह्मविद्याविशारदाय नमः ॐ समानाधिकनिर्मुक्ताय नमः ॐ सर्वलोकवशन्वदाय नमः ॐ ससुरासुरगन्धर्ववन्दिताय नमः ॐ सत्यभाषणाय नमः ॐ बृहस्पतये नमः ॐ सुराचार्याय नमः ॐ दयावते नमः ॐ शुभलक्षणाय नमः ॐ लोकत्रयगुरवे नमः ॐ श्रीमते नमः ॐ सर्वगाय नमः ॐ सर्वतो विभवे नमः ॐ सर्वेशाय नमः तुष्टाय नमः ॐ सर्वगाय नमः ॐ सर्वपूजिताय नमः